सर्वकारेण संसदः उभयोः सदनयोः सुचारु संचालनार्थं सर्वेषां राजनीतिक दलानां सहयोगः भवतु इति धिया अद्य सर्वदलीयं उपवेशनम् आकारितमस्ति। राज्यसभायाः सभापतिः एम वेंकैया नायडुः उच्चसदने विभिन्न दलानां नेतॄणां उपवेशनम् आकारितवान्। राष्ट्रपतेः निर्वाचनात् प्राक् भारतीय जनता पार्टी इति दलेन पश्चिम बंगालस्य राज्यपालः जगदीप धनखड़ः उपराष्ट्रपति पदस्य कृते एनडीए इति राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशी घोषितः। भारतेन कोविड महामार्याः विरोधे प्रवर्तिते युद्धे एकं नूतनं स्थानम् अधिगतम् अस्ति। भारतं 200 कोटिमितानां जनानां कोविड सूच्यौषधीकरणस्य उपलब्धिः प्रयासः अधिगताः। परमाणु वार्ता विवादस्य मध्ये ईरान देशस्य बृहत्तम पदक्षेपः। पूर्व विदेश मंत्रिणा माइक पोम्पियो सहिता 61 अमेरिकीय जनाः प्रतिबंधिताः। जनवरीयाम् अपि ईरान देशेन 150 अमेरिकीय जनाः आसन् प्रतिबंधिताः। सिंगापुर ओपन बैडमिंटन टूर्नामेंट इति महिला एकल स्पर्धा श्रृंखलायाः अंत्यचक्रे अद्य पीवी सिंधु चीन देशस्य वांग चीयी इत्यनया सह योत्स्यति। उपांत्यचक्रे ह्यः सिंधु जापानस्य साइना कावाकामीं पराजितवती आसीत्। भारत इंग्लैंडयोः मध्ये तिसृणाम् एकदिवसीय क्रिकेट स्पर्धानां श्रृंखलायाः अंत्यचक्रीयं द्वंद्वम् अद्य मैनचेस्टर इत्यस्य ओल्ड ट्रैफर्ड स्टेडियम इति क्रीडांगणे भविष्यति संघट्टः। अभिवादये, अहमस्मि सुनीलः जोशी, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः। सर्वकारेण संसदः उभयोः सदनयोः सुचारु संचालनार्थं सर्वेषां राजनीतिक दलानां सहयोगः भवतु इति धिया अद्य सर्वदलीयं उपवेशनम् आकारितमस्ति। राज्यसभायाः सभापतिः एम वेंकैया नायडुः उच्चसदने विभिन्न दलानां नेतॄणां उपवेशनम् आकारितवान् अस्ति। संसदः प्राविट सत्रं सोमवासरात् प्रारभ्य अगस्त द्वादशीं यावत् चलिष्यति। अस्य सत्रस्य अवसरे 18 उपवेशनानि भविष्यन्ति। राष्ट्रपतेः उपराष्ट्रपतेश्च निर्वाचन कारणेन एतद् अतिशय महत्वपूर्ण सत्रं भविष्यति। राष्ट्रपतेः निर्वाचनं सोमवासरे भविष्यति, तत्रैव उपराष्ट्रपतेः निर्वाचनं अगस्त 6 भविष्यति। भारतीय जनता पार्टी इति दलेन पश्चिम बंगालस्य राज्यपालः जगदीप धनखड़ः उपराष्ट्रपति पदस्य कृते एनडीए इति राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशी घोषितः अस्ति। नवदिल्ल्यां भाजपा दलस्य संसदीय समितेः उपवेशनस्य अवसरे एषः निर्णयः स्वीकृतः। उपवेशने प्रधानमंत्री श्री नरेन्द्र मोदी, भाजपा दलस्य अध्यक्षः जगत प्रकाश नड्डा, गृहमंत्री अमित शाह, रक्षामंत्री राजनाथ सिंहः अन्ये च वरिष्ठाः नेतारः उपस्थिताः आसन्। सभी नामों पर गौर करने के बाद हम सब लोग और भारतीय जनता पार्टी की संसदीय बोर्ड इस निष्कर्ष पर पहुंची है कि उपराष्ट्रपति पद के लिए भारतीय जनता पार्टी और एनडीए के प्रत्याशी के रूप में हमारे किसान पुत्र श्री जगदीप धनखड़ जी को हम उपराष्ट्रपति पद के लिए अपना प्रत्याशी के रूप में घोषित करते हैं। हम सब लोग जानते हैं कि जगदीप धनखड़ जी वेस्ट बंगाल के अभी गवर्नर हैं और लगभग 3 दशक तक सार्वजनिक जीवन में इन्होंने काम किया है। पश्चिम बंगालस्य राज्यपालस्य जगदीप धनखड़स्य एनडीए संयुतेः उपराष्ट्रपति पदस्य प्रत्याशित्वेन घोषणानन्तरं प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना ट्वीट संदेशः लिखितः।
कृषक पुत्र जगदीप धनखड़ स्वीय विनम्रतायै अभिज्ञायते। तस्य पार्श्वे विधि विधायी कार्याणां गहनं ज्ञानम् अस्ति। राज्यपाल पदस्य अनुभव अस्ति। अमुना सर्वदा कृषक युवक महिला वंचित जनानां कल्याणार्थम् एव कार्यं कृतम् अस्ति। प्रसीदामि यत् एषः अस्माकं उपराष्ट्रपति पदस्य प्रत्याशी भविष्यति। श्री जगदीप धनखड़ अस्माकं संविधानस्य उत्कृष्टं ज्ञानं धारयति। असौ विधायी विषयैः सम्यक्तया परिचितः अस्ति। अहं प्रत्येमि यत् एषः राज्यसभायां उत्कृष्टः अध्यक्षः भविष्यति। सहैव राष्ट्रीय प्रगतिदृशा अपि सदनस्य कार्यान्वयनार्थं मार्गदर्शनं करिष्यति। जगदीप धनखड़ एनडीए संयुतेः उपराष्ट्रपति पदस्य प्रत्याशी घोषितः अस्ति। घोषणायाः पश्चात् तस्य पैतृक ग्रामे झुंझुनू मध्ये प्रसन्नतायाः वातावरणं व्याप्तम् अस्ति। भारतेन कोविड महामार्याः विरोधे प्रवर्तिते युद्धे एकं नूतनं स्थानम् अधिगतम् अस्ति। भारतं 200 कोटिमितानां जनानां कोविड सूच्यौषधीकरणस्य उपलब्धिः प्रायशः अधिगता अस्ति। कोविड महामारीं विरुध्य प्रवर्तिते कोविड सूच्यौषधीकरणस्य अभियाने अधुना यावत् 10.98 कोटितः अपि अधिकानि सूच्यौषधीकरणानि वितरितानि सन्ति। कोविड सूच्यौषधीकरणस्य अभियानं देशे कोविड महामारीतः जनानां सुरक्षायाः एकः महत्वपूर्णः माध्यमः अस्ति। अस्य अभियानस्य निरन्तरं उच्चस्तरे समीक्षा अपि विधीयते। राष्ट्रव्यापी कोविड सूच्यौषधीकरणस्य अभियानं 21-2000 वर्षे जनवरी मासस्य 16 दिनांके प्रारब्धम् आसीत्। उत्तर प्रदेशे जालौन जनपदस्य उरई इत्यस्य कैथेरी ग्रामे बुंदेलखंड एक्सप्रेसवे इति राजमार्गस्य उद्घाटनावसरे प्रधानमंत्री उक्तवान् यत् अधुना राज्यस्य प्रतिक्षेत्रेषु विकासः संप्राप्तः अस्ति। एतेन उक्तं यत् इत्थं विकासकार्येषु असंतुलनम् अपि समाप्यते। एतदपि एकपक्षतः सामाजिक न्यायः अस्ति। श्रीमोदी उक्तवान् यत् विधि व्यवस्था सम्पर्कश्चेति क्षेत्रद्वयं तादृशं क्षेत्रमासीत् यत्र राज्यं विकासपथे पश्चवर्ती जायते स्म, किन्तु सम्प्रति एतस्मिन् क्षेत्रद्वये अपि परिष्कारः जातः अस्ति। एषः उक्तवान् यत् यादृशः विकासः अधुना विधीयते तादृशः विकासः विगत 70 वर्षेषु अपि नैव जातः। एक्सप्रेस वे इति राजमार्गस्य निर्माणे 15.18 लाख रूप्यकाणि व्ययीकृतानि सन्ति। देशस्य विकासपरियोजनाः उल्लेखयन् प्रधानमंत्री उक्तवान् यत् गतिशक्तिः इति प्रमुखयोजनया साकं 21वीं शताब्द्याः देशनिर्माणं विधीयते। श्रीमोदी एतदपि उक्तवान् यत् वर्तमान राज्यसर्वकारेण याः परियोजनाः प्रारब्धाः आसन् तेन ताः परिपूरिताः सन्ति। ये एक्सप्रेस वे यहां सिर्फ वाहनों को गति देगा इतना ही नहीं है, बल्कि ये पूरे बुंदेलखंड की औद्योगिक प्रगति को भी गति देने वाला है। इसके दोनों तरफ, इस एक्सप्रेस हाईवे के दोनों तरफ अनेक उद्योग स्थापित होने वाले हैं। यहां भंडारण की सुविधाएं, कोल्ड स्टोरेज की सुविधाएं बनने वाली है। बुंदेलखंड एक्सप्रेसवे की वजह से इस क्षेत्र में कृषि आधारित उद्योग लगाने बहुत आसान हो जाएंगे। खेत में पैदा होने वाली उपज को नए बाजारों में पहुंचाना आसान होगा। बुंदेलखंड में बन रहे डिफेंस कॉरिडोर को भी इससे बहुत मदद मिलेगी। तत्रत्य क्षेत्रस्य जल समस्याम उल्लेखयन् प्रधानमंत्री उक्तवान् यत् हर घर जल
इति प्रतिगृहं जलम् इत्याख्यया योजनया साकम् अनेन सेचन परियोजनाभिः बुन्देलखण्डस्य नैकाः समस्याः समाप्स्यन्ते। निज सम्बोधने मोदिना योगी सर्वकारस्य कार्यशैली अपि प्रशंसिता। अस्मिन् अवसरे प्रधानमंत्री नरेन्द्र मोदी वृक्षारोपणम् अपि कृतवान्। अथ च प्रधानमंत्री अस्मिन् अवसरे एकस्याः प्रदर्शन्याः अवलोकनम् अपि कृतवान्। कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयेन सद्य एव प्रतिष्ठिताः महाकवि कालिदास संस्कृत व्रति राष्ट्रीय पुरस्काराः सन्ति घोषिताः। अस्य वर्षस्य कृते एते पुरस्काराः विद्वत्त्रयाय प्रदास्यते। केरल वास्तव्याय साहित्य न्याय शास्त्रयोः विदुषे प्रोफेसर पी सी मुरली माधवन वर्याय वरिष्ठ विद्वान् इति श्रेण्यां 50,000 रूप्यकाणां पुरस्कार राशि प्रदास्यते। महाराष्ट्रस्य युव विदुषे खगोल विज्ञान गणितादि शास्त्र निष्णाताय डॉक्टर वेंकटेश्वर पै वर्याय 25,000 रूप्यकाणां सम्मान राशि प्रदास्यते। सहैव अन्ताराष्ट्रीय संस्कृत सेवा व्रतिने न्यूयॉर्क वास्तव्याय प्रोफेसर अरिंदम चक्रवर्ती वर्याय 50,000 रूप्यकाणि पुरस्कारत्वेन प्रदास्यन्ते। संसदः प्राविट सत्रतः पूर्वं ह्यः लोकसभाध्यक्षः ओम बिरला सदनस्य सुचारु संचालनस्य कृते विभिन्न दलानां नेतृभिः साकं सर्वदलीयं उपवेशनं आचरितवान्। राजनीतिक दलानां नेतृभिः लोकसभाध्यक्षाय सदनस्य सुचारु संचालनस्य कृते पूर्ण सहयोगस्य आश्वासनम् अपि प्रदत्तम्। श्री बिरला सांसदान् निवेदितवान् यत् राष्ट्रीय विषयेषु जनहित प्रकरणेषु च ते स्वस्थ चर्चां कुर्युः। एतेन प्रोक्तं यत् लोकसभायाः सुचारु संचालने सर्वैः दलैः पूर्ण सहयोगः प्रदेयः। ईरान देशेन पूर्व विदेश मन्त्रिणा माइक पोम्पियो सहितेन एकषष्टिः अमेरिकीय जनानां विरोधे प्रतिबंधस्य घोषणा विहिता। ईरान देशेन एतेषु सर्वेषु एकस्य असंतुष्टस्य ईरान देशीय समूहस्य समर्थनस्य आरोपः आरोपितः। मुजाहिदीने खल्क नामकम् अमुम संघटनम् ईरान देशस्य आतंकी समूहः अस्ति घोषितः। पीवी सिंधुः सिंगापुर ओपन बैडमिंटन टूर्नामेंट इति महिला एकल स्पर्धा श्रृंखला मालिकायाः अन्त्यचक्रं सम्प्राप्ता अस्ति। अन्त्यचक्रे अद्य पीवी सिंधुः चीन देशस्य वांग चीयी इत्यनया सह योत्स्यति। उपान्त्यचक्रे ह्यः सिंधुः जापानस्य सायना कावाकामिं पराजितवती। अस्मिन् वर्षे एषः तृतीयः अवसरः अस्ति यदा सिंधुः कस्यापि प्रतियोगितायाः अन्त्यचक्रं सम्प्राप्तास्ति। भारतौ इंग्लैण्डयोः मध्ये तिसृणाम् एकदिवसीय क्रिकेट स्पर्धानां श्रृंखलायाः अन्त्यचक्रीयं द्वन्द्वम् अद्य मैनचेस्टर इत्यस्य ओल्ड ट्रैफर्ड स्टेडियम इति क्रीडांगणे क्रीडिष्यते। श्रृंखलायाम् उभे अपि दले एकैकांकार्जनपूर्वकं समानतायां स्तः। एतद्वार्ता संस्करणं अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।